चलच्चित्रविलोकनार्थं स्वागतम्। भारतीयसंस्कृतेराधाराणां वेदोपनिषदाम् इतिहासपुराणानां च विषये के वा अज्ञाः। रामायणमहाभारते इतिहासकाव्ये ते महाकाव्ये च स्तः। रामायणम् आदिकाव्यम् इति प्रख्यातम्। यो धीमान् इदं सुन्दरं काव्यं रचयामास स एव आदिकविर्वाल्मीकिः। तस्य महामहिम्नः चरितं स्मारयितुमेव इदं कथाचित्रं निर्मितम्। मुहूर्तमात्रं नेत्रे मीलयन्तु, मनसि मध्यभारतस्य घोरारण्यमूहन्तां बृहन्मार्गं दक्षिणापथं तत्र गच्छतो यात्रिणश्च पश्यन्तु। मार्गे गच्छतां वणिजां हिंस्रप्राणिभ्यः क्रूरचोरेभ्यश्च सदा कालं तीव्रा भीतिर्वर्तते स्म। तस्मिन्नेव वने कश्चित् व्याधकुटुम्बः वर्तते स्म। तस्य कुटुम्बस्य बालकः रत्नाकरो नाम। बाल्यादपि स विचक्षणः। वृक्षारोहणे विविधविशिष्टफलसङ्ग्रहणे च पारङ्गतोऽयं। प्राप्ते काले कामपि व्याधिं परिणीय गृहस्थो बभूव रत्नाकरः। तथैव विस्तृतकुटुम्बभरणार्थं बहुधनं व्ययीकृतम्। तावत्पर्यन्तं विशिष्टमधुफलचर्ममांसादिविक्रयेण जीवन् रत्नाकरः विधिवैकट्येन दक्षिणापथे भीकरश्चोरो बभूव। काले तस्य नाम वर्तकाणाम् अतिभीतिदायकं जातम्। अहोरात्रं तेन मार्गेण गच्छतां वणिजां रत्नाकरस्य जागरूकताभ्यां नेत्राभ्यां स्वात्मरक्षणं दुश्शक्यमासीत्। एकस्मिन् वृक्षे प्रतीक्षमाणः पर्णेषु प्रच्छन्नः जनेष्वागच्छत्सु मुहुर्दागत्य समग्रमपि वित्तं लुण्ठति स्म। एकस्मिन् दिवसे सप्तर्षयः तत्राजग्मुः। तेषां पोटलिकाः मालाश्च दृष्ट्वा कीदृशं भाग्यं मम, तासु पोटलिकासु अमूल्या सम्पत्तिः स्यात्, सर्वं नेष्यामि गृहम् इति चिन्तयामास वृक्षे स्थितः रत्नाकरः। तेषु समीपे चरत्सु शाखायाः कूर्दितः रत्नाकरः, अरे जानीध्वे वा इदं मम रत्नाकरस्य वनम्, अपसरत, सर्वं धनमत्र स्थापयत इत्युवाच। ऋषयः जहासुः, भोः वयं ऋषयः योगिनः, अस्मासु धनम् आभूषणानि च कथं वा स्युः? तदास्तां त्वम् अनेन पथा गच्छतां यात्रिणां धनं लुण्ठसि, किम् अनेन कर्मणा पापं न जायते इत्युचिरे। अरे युष्माकम् अकिञ्चनत्वेन मया किं लब्धम्? ऋषयो वा न वा मया न गण्यते। दत्तमे युष्मद्वित्त सर्वस्वं। मम कुटुम्बं यूयं पालयथ वा यूयं भोजयथ वा नैव खलु इति क्रुद्धो जुघोष। हसन्तो मुनयः इदमब्रुवन्, तदपि सत्यमेव, स्वजनपोषणं गृहस्थधर्मः। परन्तु त्वत्कर्मजं पापं तव स्वजनाः बिभ्रति किं? कदाचित् अचिन्तयः? तच्छ्रुत्वा रत्नाकरः, ये मम कर्मफलं भुञ्जते त एव मम पापस्यापि भर्तारः। ज्ञातं युष्माभिः? अयि दत्त तावत् निष्कास्य समर्पयत, यदि यद्यस्ति जिजीविष इति भर्त्सयाञ्चक्रे। अहो तथा वा, भवतु तन्नाम। त्वं सकृत् गृहं गत्वा तावत् पृष्ट्वा पुनरागच्छ, वयम् अत्रैव प्रतीक्षामहे इति भगवन्तो मुनयः तमाहुः। तां वाचं श्रुत्वा दस्युरसौ जहास। वृद्धाः मूढाः, मां किं मूर्खं वित्था? मयि क्षणार्धकालं विमुखी भवति ऊष्मके हिमबिन्दव इव यूयम् अन्तर्धानं गमिष्यथ। गृहमहं गमिष्यामीति मास्म मन्विध्वं दत्त इति। ऋषयः, अयि दस्यो, वयं किं धावितुं शक्नुमः? वृद्धाः स्मः रे, कथं वा द्रवामहे? माते शङ्काभूत्। विस्रम्भेण गच्छ तावत् त्वद्गेहम्
इति आश्वासयामासुः। पर्यालोच्य रत्नाकरः अङ्गीचक्रे। ऋषीन् तत्रैव स्थातुम् आज्ञापयित्वा लघुगृहं गतवान्। भार्यां पुत्रान् पितरौ च आहूय परिपपृच्छ, ननु यूयं सर्वे मत्कर्मजं किल्बिषं भरत इति। तस्य पत्नी, पश्यतु भर्तः, भवान् आवश्यकान् द्रव्यान् गृहमानीयात्। अहं तान् उपयुज्य कुटुम्बं पालयेयम्। न हि तावत् भवतः सुकृते दुष्कृते वा मम संयोगः इति तस्या मतं स्पष्टीचकार। पुत्रा अपि मातुर्वाक्यं समब्रुवन्त। पितरावपि तथैव बभणतुः। रत्नाकरः तदिदं कठोरं वास्तवं विज्ञाय भीतो दुःखितश्च आर्तः रुदन् प्रतीक्षमाणं ऋषिसमूहं प्रति दधाव। अहो भगवन्तः, मया घोरः अपराधः कृतः, मां क्षमन्ताम्, अस्य तरणोपायं दर्शयन्तु, रक्षन्तु माम् इति सस्वरं रुरोद। ऋषयः, अयि भद्रा, मा रुद, त्वया कार्यमेकमनुष्ठेयं। वयं ते जपं तपश्च उपदिशामः। यावदस्माभिः पुनरागम्यते तावत् तपसि लीनो भव इति तं सान्त्वयाञ्जग्मुः। रामनाम्नः अक्षरे परिवर्त्य मरा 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 इति बोधयित्वा जग्मुस्ते अगाधसत्त्वाः। रत्नाकरस्तु सदा अत्यक्तकर्मा, एकाग्रतया धिया सर्वं साधयति स्म। अतः तपोपि सुकरमभूत्। एकत्रोपविष्टः निमीलितनेत्रः तेपे मरा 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 इति जपन्। विविधाः कीटाः तस्य निश्चले देहे अश्मनीव भ्रमन्ति स्म। तं परीत्य पिपीलिकाः वल्मीकमेकं प्रचक्रिरे, तदापि निष्पन्द आसीत् रत्नाकरः। बहोः कालादनन्तरं ऋषयः तेन मार्गेण पुनराययुः। तपस्विनि रत्नाकरे प्रीताः रत्नाकर, अयि रत्नाकर, बहिरेहि इति आह्वयामासुः। तच्छ्रुत्वा रत्नाकरः मेरोः सूर्य इव वल्मीकं भित्त्वा बहिराययौ। योऽसौ ऋषिः वल्मीकादुत्थितः स वाल्मीकिरिति कीर्तितः। महर्षेर्वाल्मीकेराश्रमः तमसाया नद्यास्तीरे बभूव। एकदा देवर्षिर्नारदः वाल्मीकिं द्रष्टुकामः तस्य धाम प्रपेदे। तस्मै स्वागतं व्याहृत्य ब्रह्ममानसपुत्रं प्रश्नमेकं वाल्मीकिः पपृच्छ। हे देवर्षे, त्वं सर्वान् लोकान् चिरं भ्रमसि, अतः त्वम् अस्य उत्तरं जानीषे इति मन्ये। नन्वहं जिज्ञासुः, कृपया तावत् मां वद। किम् अस्मिन् जगति कोऽपि एकः वर्तते यः धर्मात्मा, सत्यवाक्यः, वीर्यवान्, विनयी च, यः सर्वथा नैष्ठिकः? मम जिज्ञासां तावत् सफलीकुरुष्व इति। अवश्यं करिष्ये, कुतो न, तादृशः पुरुषोत्तमः अस्त्येव। इहैव तावत् दाशरथी रामः अयोध्यां बिभर्ति। सः सर्वसद्गुणसम्पन्नः, ततो गरीयान् न हि सम्प्रति वर्तते। तस्य कथापि सुन्दरी इति संक्षेपेण रामोदन्तं वाल्मीकिं प्रति प्राह। तया कथया सुप्रीतो वाल्मीकिः सकार्तज्ञं नारदं ववन्दे। हृष्टो नारदः ततः प्रायात्। परेद्युः ऋषिः शिष्येण भारद्वाजेन सार्धं तमसां जगाम। तत्र वृक्षस्यैकस्य शाखायां क्रौञ्चदम्पती ददर्श। हा, अतितरां सुखिनौ स्तः इति तावेव पश्यन् चिन्तयान् जगाम। सुखेन कूजन्तं तयोरेकं व्याधः कश्चन वृक्षान्तरितः शरेण विव्याध। क्रौञ्ची मारितं सयुजं विलोक्य दुःखार्ता विललाप। व्याधस्य कुकृत्यमिदं दृष्ट्वा प्रकृतिकरुणः वाल्मीकिस्तस्मै क्रुद्धः सन्, अरे व्याध, किमकरोस्त्वं? निष्पापिणौ पक्षिणौ, हा मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः। यत् क्रौञ्चमिथुनातेकमवधीः काममोहितम् इति तं शशाप।
मा निषाद प्रतिष्ठा त्वमगमः शाश्वतीः समाः यत्क्रौञ्च मिथुनादेकम् अवधिः यत्क्रौञ्च मिथुनादेकमवधिः काममोहितम् मा निषाद इत्ययं श्लोकः काव्येतिहासे प्रथितः। शोकेन समुद्भूतश्लोकः तालबद्धः गानार्हः च बभूव। तदैव जगति काव्यमुदीयाय। अनेन स्वयं वाल्मीकिश्चकितो बभूव। कथमपि शोकश्लोकत्वमागतः इति स विस्मयताङ्गतः। एवं विस्मिते मुनौ ब्रह्मा तस्य सद्म आससाद। अतिमुदितो ऋषिः अर्घ्यपाद्यासनादि सकल सत्कर्मभिः धातारं समुपतस्थे। वाल्मीकिं ब्रह्मा बभाषे, वत्स चिन्तां विस्मयं च त्यज। अयं वृत्तान्तः पूर्वयोजितः, तस्मात् नात्र कार्या विचारणा। ममादेशेन सरस्वती तव वाचं प्रेरयामास। अनेनैव छन्दसा नारदकथितां रामकथां रचय। तुभ्यं सर्वेषां पात्राणां भावनाः विचारांश्च अवगन्तुं दिव्यां दृष्टिं प्रदास्याम्यहम्। तवेदं कर्म यावत् स्थास्यन्ति गिरयः सरितश्च जगति तावत् दृढं स्थास्यति। स्वस्ति तेस्तु इत्युक्त्वा वाल्मीकिमाशिषा सम्भाव्य अन्तर्दधे। ब्रह्मणि गतेऽपि चिरादयं ऋषिः चिन्तामग्नः बभूव। पूर्वं रत्नाकरे सति स्वात्मनि सप्तर्षिभिरुक्तं वचनमेकं सस्मार। तैरुक्तं महत्कार्यमिदमेव स्यात् इति वेणन् काव्यरचनामारेभे। शिष्टं तु ऐतिह्यं, सुन्दरं मनोहरं सुललितं च ऐतिह्यं तदिदं रामायणं महाकाव्यम्। अत्रेदम् अवधेयं यत् बाल्ये एव वाल्मीकिः स्वपित्रा प्रचेतसा वियुक्तः व्याधैः पालितः इति केषुचन ग्रन्थेषु पठ्यते। वाल्मीकेर्भगवतः स्फूर्तिदायिकां कथां श्रोतुम् उपस्थितेभ्यः भवद्भ्यः सर्वेभ्यः अस्माकं हार्दाः धन्यवादाः। कूजन्तं राम रामेति मधुरं मधुराक्षरं। कूजन्तं राम रामेति मधुरं मधुराक्षरम्। आरुह्य कविता शाखाम् आरुह्य कविता शाखाम् वन्दे वाल्मीकि कोकिलं। वन्दे वाल्मीकि कोकिलम्।